सञ्चारपद्धतिः एकादशी अग्रतस्ते गमिष्यामि मृद्नन्ति कुशकण्टकान् इति सीतापि यद्वृत्तिं येष प्रणमामि ताम् अग्रतस्ते गमिष्यामि मृद्नन्ति कुशकण्टकान् इति सीतापि यद्वृत्तिं येष प्रणमामि ताम् शरदशतमम्बपादुके स्यां समयाहूतपितामहस्तु तानि मणिमण्टपिकासुरङ्गभर्तुः त्वदधीनानि गतागतानि पश्यन् त्वदधीनपरिक्रमो मुकुन्दः तदधीनस्तव पादुके विहारः इतरेतरपारतन्त्र्यमित्थं युवयोः सिद्धमनन्यतन्त्रभूम्नोः रजसा तमसा च दुष्टसत्त्वे गहने चेतसि मामके मुकुन्दः उचितं मृगया विहारमिच्छन् भवती मादृतपादुके पदाभ्याम् क्षमया जगतामपि त्रयाणाम् अवने देवि पदावनि त्वयैव अभिगम्यतमोऽपि संश्रितानाम् अभिगन्ता भवति स्वयं मुकुन्दः शिरसा भवतीं ददाति कश्चित् विधृतः कोऽपि पदस्पृशा भवत्या उभयोर्मधुवैरिपादरक्षे त्वदधीनां गतिमामनन्ति सन्तः स्पृशतः शिरसा पदेन च त्वां गतिमुद्दिश्य मुकुन्दपादुके द्वौ अवरोहति पश्चिमः पदात् स्वात् अधिरोहत्यनगस्तदेव पूर्वः समयेष्वपदिश्य जैत्रयात्रां विविधान्तः पुरवागुराव्यतीतः नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः निजसंहननप्रसक्तलास्यं चरति त्वामधिरुह्य रङ्गनाथः पदरक्षिणि पावनत्वमास्तां रसिकास्वादमतः परं न विद्मः पदयोरनयोः परस्य पुंसः त्वदनुग्राह्य विहारपद्धतेर्वा शिरसो मणिपादुके श्रुतीना मनसो वा मम भूषणं त्वमेका कृपया मधुवैरिपादरक्षे कठिने चेतसि मामके विहर्तुं मकुटेषु दिवौकसां विधत्ते भवती रत्नविसंस्तुलेषु योग्याम् चरणद्वयमर्भकस्य शौरेः शरदम्बोरुहचातुरीधुरीणं शकटासुरताडनेऽपि गुप्तं तव शक्त्या किल पादुके तदासीत् उत्तस्तुषोरङ्गशयस्य शेषात् आस्थानसिंहासनमारुरुक्षोः मध्ये निशान्तं मणिपादुके त्वां लीलापदन्याससखीं प्रपद्ये प्राप्ताधिकाराः पतयः प्रजानाम् उत्तंसितामुत्तमपादुके त्वां रङ्गेषु स्वैरविहारकाले संयोजयन्त्यङ्घ्रिसरोजयुग्मे त्वयानुबद्धां मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः निशामयन्तो न पुनर्भजन्ते संसारकान्तारगतागतानि व्यूहानुपूर्वीरुचिरान् विहारान् पदक्रमेण प्रतिपद्यमाना बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीं पदेषु मन्देषु महत्स्वपि त्वं निरन्ध्रसंश्लेषवती मुरारेः प्रत्यायनार्थं किल पादुके नः स्वाभाविकं दर्शयसि प्रभावम् कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगतो विभूत्यै अवैमि नित्यं मणिपादुके त्वा आकस्मिकीं रङ्गपतेः प्रसत्तिम्
उपागतानामुपतापशान्त्यै सुखावगाहां गतिमुद्वहन्तीं पश्यामि शौरेः पदवाहिनीं त्वां निम्नेषु तुङ्गेषु च निर्विशेषा सह प्रयाता सततं प्रयाणे प्राप्तासने संश्रितपादपीठा अलङ्घनीया सहजेन भूम्ना छायेव शौरेर्मणिपादुके त्वं पदस्पृशारङ्गपतिर्भवत्या विचक्रमे विश्वमिदं क्षणेन तदस्य मन्ये मणिपादरक्षे त्वयैव विख्यातमुरुक्रमत्वम् सञ्चारयन्ती पदमन्वतिष्ठः सहायकृत्यं मणिपादरक्षे मातस्त्वमेका मनुवंशगोप्तुः गोपायतो गौतमधर्मदारान् त्वत्तस्त्रिविष्टपचरान् सपत्नयिष्यन् आरुह्यताक्ष्यमवरुह्य च तत्क्षणेन शुद्धान्तभूमिषु पुनर्मणिपादरक्षे विश्राम्यति त्वयि विहारवशेन शौरिः विक्रम्य भूमिमखिलां बलिना प्रदिष्टां देवे पदावनि दिवं परिमातु कामे आसीदतो दिनकरस्य करोपतापात् संरक्षितुं पदसरोजमुपर्यभूस्त्वम् तत्सङ्गमानन्ननु सकृद्विधि सम्प्रयुक्ता शुद्धिं परामधिजगाम शिवत्वहेतुं रङ्गाधिराजपदरक्षिणि कीदृशी सा गङ्गा बभूव भवदीयगतागतेन वृद्धिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः सञ्चारतस्तव तदा मणिपादरक्षे वृन्दावनं सपदि नन्दनतुल्यमासीत् मातस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते नाथस्य साधुपरिरक्षणकर्मणि त्वं दुष्कृद्विनाशनदशासु विहङ्गराजः पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधीकररुहैर्भजते विकल्पं नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनमविकल्पसमाधियोग्या अक्षेत्रविद्भिरधिगन्तुमशक्यवृत्तिः मातस्त्वया निरवधिर्निधिरप्रमेयः रथ्यान्तरेषु चरणावनिरङ्गसङ्गी वात्सल्यनिघ्नमनसा जनसात्कृतोऽसौ सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वर्त्मना भगवतोऽपि गतिर्भवत्या ईष्टे पदावनि पुनः कैवेतरेषां व्यावर्तनस्य विषमादपथप्रचारात् रङ्गेश्वरेण सह लास्यविशेषभाजो लीलोचितेषु तव रत्नशिलातलेषु मध्ये स्थितानि कतिचिन्मणिपादरक्षे सभ्यान् विशेषमनुयोग्यतुमिति प्रतीमः नित्यं पदावनि निवेश्य पदं भवत्यां निष्पन्दकल्पपरिमेयपरिच्छदानि शृङ्गारशीतलतराणि भवन्ति काले रङ्गेश्वरस्य ललितानि गतागतानि भोगार्चनानि कृतिभिः परिकल्पितानि प्रीत्यैव रङ्गनृपतिः प्रतिपद्यमानः पश्यत्सु नित्यमितरेषु परिच्छदेषु प्रत्यासनं भजति काञ्चनपादुके त्वाम् अन्तस्तृतीयनयनैः स्वयमुत्तमाङ्गैः आविर्भविष्यदतिरिक्तमुखाम्बुजैर्वा यस्यन्ति रङ्गरसिकस्य विहारकाले वारक्रमेण कृतिनो मणिपादुके त्वां रङ्गेश्वरे समधिरूढविहङ्गराजे मातङ्गराजविधृतां मणिपादुके त्वाम् अन्वासते विधृतचारुसितातपत्राः स्वर्गौकसः सुभगचामरलोलहस्ताः
विष्णोः पदं गतिवशादपरित्यजन्तीं लोकेषु नित्यविषमेषु समप्रचाराम् अन्वेतुमर्हति धृतामखिलैः सुरेन्द्रैः गङ्गा कथं नु गरुडध्वजपादुके त्वाम् भिक्षामपेक्ष्य धनुजेन्द्रगृहं प्रयातुः गुप्ते गवां विहरतो वहतश्च दूत्यं तत्तादृशानि चरणावनिरङ्गभर्तुः त्वत्सङ्गमेन सुभगानि विचेष्टितानि निर्व्यज्यमाननवताळलयप्रतिम्ना निर्यन्त्रणेन निजसञ्चरणक्रमेण बृह्नासि रङ्गनृपतेर्मणिपादुके त्वं दुःखात्मकान् प्रणमतां दुरितप्ररोहान् नित्यं य एव जगतो मणिपादरक्षे सत्तास्थितिप्रयतनेषु परं निदानं सोऽपि स्वतन्त्रचरितस्त्वदधीनवृत्तिः का वा कथा तदितरेषु मितं पचेषु निर्विष्टनागशयनेन परेण पुंसा न्यस्ते पदे त्वयि पदावनिलोकहेतोः स्वर्गौकसां त्वदनुधावनतत्पराणां सद्यः पदानि विपदामपदं भवन्ति शरदुपगमकाले सन्त्यजन् योगनिद्रां शरणमुपगतानां त्राणहेतोः प्रयास्यन् जलधि दुहितुरङ्गान् मन्दमादाय देवी त्वयि खलु निददाति स्वं पदं रङ्गनाथः स्पृशसि पदसरोजं पादुके निर्विघातं प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम् अपरमपि मुरारेः पूर्वमाभीरकन्यासु अभिसरणविधीनामग्रिमा साक्षिणी त्वम् प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् विविधवपुषि देवे विभ्रमद्यूतकाले अभिलषितसपत्नी गेहयात्रा विघातं ग्लहयति रहसि त्वां षोडशस्त्रीसहस्रं तटभुवि यमुनायाश्छन्नवृत्तौ मुकुन्दे मुहुरधिगमहेतोर्मुह्यतां यौवतानां शमयितुमलमासीत् शङ्खचक्रादिचिह्ना प्रतिपदविचिकित्सां पादुके पद्धतिस्ते अधिगतबहुशाखान् मञ्जुवाचः शुकादीन् सरसिजनिलयायाः प्रीतये सङ्ग्रहीतुं प्रकटितगुणजालं पादुके रङ्गबन्धोः उपनिषदटवीषु क्रीडितं त्वत्सनाथं मुनिपरिषदि गीतं गौतमीरक्षणं ते मुहुरनुकलयन्तो मञ्जुवाचः शकुन्ताः उषसि निजकुलायादुत्थिता दण्डकेषु स्वयमपि पदरक्षे स्वैरमां म्रेडयन्ती यमनियमविशुद्धैर्यं न पश्यन्ति चित्तैः श्रुतिषु चुलकमात्रं दृश्यते यस्य भूमा सुलभनिखिलभावं मांसदृष्टेर्जनस्य स्वयमुपहरसि त्वं पादुके तं पुमांसम् निधिमिव निरपायं त्वामनाधृत्य मोहात् अहमिव मम दोषं भावयन् क्षुद्रमर्थं मयि सति करुणायाः पूर्णपात्रे त्वया किं परमुपगमनीयः पादुके रङ्गनाथः कमपि कनकसिन्धोः सैकते सञ्चरन्तं कलशजलधिकन्या मेदिनी दत्तहस्तम् अनिशमनुभवेयं पादुके त्वय्यधीनं सुचरितपरिपाकं सूरिभिः सेवनीयं परिसरमुपयाता पादुके पश्य मातः कर्णविलयखेदात् कान्दिशीके विवेके पुरुषमुपनयन्ति पुण्डरीकाक्षमग्रे पुनरुदरनिवासक्लेशविच्छेदनं नः सा मे भूयात् सपदि भवती पादुके तापशान्त्यै यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः सौदामन्या सह कमलया सह्यजा वृद्धिहेतुः काले काले चरति करुणावर्षुकः कृष्णमेघः सत्याल्लोकात् सकलमहितात् स्थानतो वा रघूणां
शङ्गे मातः समधिकगुणं सैकतं सह्यजायाः पूर्वं चिरपरिचितं पादुके यत्यजन्त्या नीतां नातस्तदिदमितरन्नीयते न त्वयासौ अग्रे देवि त्वयि सुमनसामग्रिमैरन्तरङ्गैः विन्यस्तायां विनयगरिमा वर्जितादुत्तमाङ्गात् दत्ते पादं दरमुकुलितं त्वत्प्रभावातिशङ्की देवः श्रीमान् दनुजमथनो जैत्रयात्रास्वनन्यः पौरोदन्तान् परिकलयितुं पादुके सञ्चरिष्णोः व्यक्ताव्यक्तावशिकविशिखा वर्तनीरङ्गभर्तुः पेलातीतश्रुतिपरिमलैर्व्यक्तिमभ्येति काल्ये विन्यासैस्ते विबुधपरिषन्मौलिविन्यासदृश्यैः आसंस्कारात् द्विजपरिषदा नित्यमभ्यस्यमाना श्रेयो हेतुः शिरसि जगतस्थायिनी स्वेन भूम्ना रङ्गाधीशे स्वयमुदयिनी क्षेप्तुमन्धं तमिस्रं गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वं भवतीं परस्य पुरुषस्य रङ्गिणः महिमानमेव मणिपादुमन्महे कथमन्यता स्वमहिमप्रतिष्ठितः प्रतितिष्ठति त्वयि पदात्पदं प्रभुः तिथिरष्टमी यदवतारवैभवात् प्रथमातिथिस्त्रिजगतामजायत मणिपादुके तमुपनीय वीथिकासु अतिथीकरोषि तदनन्यचक्षुषाम् अपारप्रख्यातेरशरणशरण्यत्वयशसा अनुत्वं रङ्गेन्दोश्चरणकमलस्यापि शरणं यया लभ्यः पङ्गुप्रभृतिभिरसौ रङ्गनगर प्रतोळीपर्यन्ते निधिरनघवाचां निरवधिः तत्तद्वासगृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणः वाल्लव्यादविभक्तमन्तरगतिस्त्वं मे गतिः पादुके लीलापङ्कजहल्लकोत्पलगळन्माद्वीकसेकोत्थिता यत्रामोदविकल्पना विवृणुते शुद्धान्तवारक्रमम् सम्भवतु पादरक्षे सत्यसुपर्णादिरौपवाह्यगणः यात्रासुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति सम्भवतु पादरक्षे सत्यसुपर्णादिरौपवाह्यगणः यात्रासुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति इति श्रीरङ्गनाथपादुकासहस्रे सञ्चारपद्धतिः एकादशी।